शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्यता प्रधानपुरुषेश्वरः नारसिंहोपश्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूताधिर्द्रव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरोत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मामनुस्त्वष्टास्तविष्टस्तविरोध्रुवः अग्रायुषाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्य ककुब्धाण पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षकृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्म विश्वरिता प्रियाभवः संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सर्वादृच्युतः वृषाकप्रमेयात्मा सर्वयोग विनिःसृतः वसुरसमनः सत्यस्मात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वर्योनिशुश्रवाः अमृतः शाश्वतस्थानुरवरारोहो महत्तपाः सर्वगः सर्वविद्भानुरस्वक्षिणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुरतरंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुरजगदादिजः अनघो विजयोजिता भुवनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः संग्रसर्गो धृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी विरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपश्रीमानमयी महाधृधृक् महेश्वासो मही भर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बतिः मरिचरदमनो हंसस्वपर्णो भजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सुं वसन्धाता सन्धिमा स्थिरः अजोदर्मर्शनशाष्टाभिश्रुतात्मा सुरारिः गुरुर्गुरुतमोधाम सत्यसत्यपराक्रमः निमिषोन्निमिषस्त्रविभाजस्पतिरुधारधीः अग्रणग्रामनिश्रीमान्यायोनिता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनोन्निवृत्तात्मा समृतः सम्प्रमर्दनः अहस्संवर्तकोवन्निरनीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कृता सत्कृतस्साधुर्जन्नरनारायणो नरः असङ्ख्यो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः यथार्थसिद्धिसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णु वृषप्रभा वृषोदरः वर्धनो वर्धमानश्च वियुक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शपविष्टप्रकाशणः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुधभो भानुशशबिन्दुसरेश्वरः औषधं जगतस्यैतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोदलः कामः कामकृत्कान्तः कामः कामप्रदः प्रदुः युगादिकुर्युगाभरतो नैकमायो महाषणः अदृश्यो व्यक्तरूपश सहस्रजितदन्तजित इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषो वृषः क्रुधः क्रुधकृत्कृतायुषबाहुर्मयीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादितिव पुरन्दरः अशोकस्तारणस्तारशूरश्चौरजनेश्वरः अनुकूलशतावर्तः पद्मीबुधुर्वीक्षणः पद्मनाभोरिविन्दाक्षपद्मकरवशरीरथ महर्दुर्धात्मा माक्षो गरुडध्वजः अतुलशरभो भीमसमयुज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितञ्जयः विक्षरो रहितो मार्गो हेतुर्धामोदरस्सः महीधरो महाभागो वेगवान् मिताषणः उद्भवक्षोभनोदेव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहणौघः व्यवसाय व्यवस्थान संस्थानस्थानतुध्रुवः परर्धि परमस्पष्टस्तुष्टपुष्टसुवेक्षणः रामो विरामो विरजो मार्गो नयो नयोन्यः वीरशक्तिमतान् श्रेष्ठो धर्मो धर्मोद्युत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भशत्रुगणो व्याप्तो वायुर्दोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महार्धनः अनिर्भिन्नस्तविष्टो भूर्धर्मयूप महामखः नक्षत्रनेमिर नक्षत्रिक्षमक्षामस्समह्यनः यज्ञेज्यो महिज्यश्च क्रतुसत्रमृताङ्गतिः सर्वदर्शि मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनश्वपशव्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सिरत्नगर्भो धनेश्वरः धर्मगुब्धर्मगुद्धर्मि सदसच्छरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गपस्त्रीमि सत्वस्य सिंहोभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवृद्गुरुः उत्तरो गोपतिरगुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्भोक्ता कवीन्द्रो भूरिदक्षिणः
सोमपूमृतपस्सोमपुरुजित् पुरुषोत्तमः विनयोजय सत्यसन्धोदाचार्य साधताम्पतिः जीवो विनीता साक्षी मुकुन्दमितविक्रमः अम्भो निधिरनन्तात्मा महोदशयोऽन्तकः अजोमार्य स्वाभाविजिता मित्रप्रबोधनः आनन्दोनन्दनो नन्दधर्मातिविक्रमः महर्षिकपिलाचार्यकृतज्ञो मैथिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दसुषणः कणकाङ्गदी गुह्यो कबीर गहणगुप्तश्च गदाधरः वेदास्वाङ्गो जितकृष्णधरशङ्कर्षणोच्युता वरुणो वारुणो वृक्षपुष्कराक्षो महावनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णुगतिसत्त्वः सुवर्णवाखण्डपरशुरदारुणो द्रवणप्रदः दिवस्वक्स्रवद्रगव्यासो वाचस्पतिरयोनिजः त्रिसामासामकस्सामनिर्वाणं भिषजं भिषक सन्न्यासकृतसमशान्तो निष्ठाशान्त्यपरायणं शुभाङ्गः शान्तदस्रष्टा कमलः कमलेशया गोहितो गोपतिर्गुप्ता वृषभाक्षो वृषप्रिया अनिवर्ति निवृत्तात्मा संक्षिप्ता क्षिमकृच्छ्वः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्री च श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्री श्रीमालङ्कुतरयाश्रया शक्षस्वङ्गसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिश्छन्न संशयः उदीर्ण सर्वतश्चक्षुरनिश शाश्वतस्थिरः भूषयो भूषणो अर्चिष्मान्नर्चितकुम्भो शुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो विक्रमः कालनेमिनि आवीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशहारिः कामदेव कामपालः कामीकान्तकृतागमः अन्यर्देशो पर्विष्णुर्वीरोणन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मद्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा मोहरः महाक्रतुर्महायज्वा महायज्ञ महाहवि स्तव्यस्तव प्रियस्तोत्रसति स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनामयः मनोजवस्तीर्थकरो वसरिता वसप्रदः वसप्रदो वासुदेव वसुरसुमनाहविः सद्गति सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो युधिष्ठिरः सन्निवास सुयामणः भूतावासु वासुदेव सर्वासु नलयो नलः दर्पः दर्पदो दृप्तो दर्दरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतारणः एकोनैकः स्वः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हिमाङ्गवराङ्गश्चन्द्राङ्गदी वीरः विश्वशून्यो कृताशीलः अमाणीमाणधोमन्योलोकस्वामी त्रिलोकधृग सुमेधा मेधयोधन्यो सत्यमेधा धराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गजाग्रुजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गसुतन्तुस्तन्तुप्रदनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरत्नाभः सुलोचना अर्को वायन सरस्रङ्गे जयन्तः सर्वविजयी स्वर्णविन्दरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमतः कुन्दरः कुन्दः परजन्यः पावनो निलः अमृतांशो मृतवोऽपि सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजित् शत्रुतापणः न्यग्रोधोदुम्बरो श्वत्थश्चानूरान्ध्रनिषूदनः सहस्रार्चितसप्तजिह्वः सप्तयजा सप्तवाहनः अमूर्तिर्नभोचिन्त्य भयकृतभयनाशनः अनुरबृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रम श्रमण क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिताधमः अपराजित सर्वसो नियन्ता नियमो यमः सत्त्वान् सात्विक सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रेकृत् प्रीतिप्रथनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग् विभुः रविर्वरोचनः सूर्यस्वेदार विलोचनः अनन्तो हुतभुत्पोक्ता सुखदो नैकुजोग्रुजः अनिर्वण्य सदामनिशीलोकाधिष्ठानमत्वतः सनात्सनातनतमः कपिलः कपिरप्ययः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरोदकुण्डलीचक्रे विक्रम्योर्जितशासनः शब्दादिक शब्दशशिरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमणावरः विधिवर्तमो विधवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्प्रियः पुण्यो दुष्प्रणाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो नन्तरसिर्जितमन्योर्भयापः चतुरस्त्रोगभीरात्मविदुषो व्यदिशो दिशः अनादिर्भुर्भो लक्ष्मीसुविरोचिराङ्गदः जननो जनजनमाधिर भीमो भीमपराक्रमः आधारणयोधाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पुनः प्रमाणं प्राणलीयः प्राणभृत्पादजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरादिकः भूर्भुवः स्वस्तुरस्तारसविता प्रपितामहः यज्ञो यज्ञपतिर्यजवायज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृद्यज्ञ यज्ञसाधनः यज्ञान्तक्रोध यज्ञकुह्यमन्नमन्नादयैव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन सृष्टाक्षितिषा पापनाशना शंकवृंदन केचक्रीशारंगधर्मा गदाधरः रसांगवाय रक्षोभ्य सर्वप्रहरणायुधः ओम